शंश सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं हसितं गर्जितं मेघक्षत्रम् तं त्रैलोक्यनाथं तपतिदिनकरं तं त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यं कमलमनहरं शाकिनीकालरूपम् रं रामदूतं रणगजदमितं रावणच्छेददक्षम् बं बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बम् मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकिनीनां हुंकारबीजं हनति हनुमतं हन्यते शत्रुसैन्यम् दन्दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम् चाटितं वै सकलभुवतलं योगिनी वृन्दरूपम् शं क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम् क्षेमतत्त्वं धनुरुहकुलम् उच्यते बिम्बकारम् कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपम् रां रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् वं वेदतत्त्वं बहुरचयजुषं सामचाथर्वरूपम् कं कन्दने ननु कमलतले राक्षसान् रौद्ररूपान् खं खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् त्रिभुवनपठितम् वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां जरवमनशिरः पीडने नाशकस्त्वम् शंश सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं हसितं गर्जितं मेघक्षत्रम् तं त्रैलोक्यनाथं तपतिदिनकरं तं त्रिनेत्रस्वरूपम्
कन्दर्पवश्यं कमलमनहरं शाकिनीकालरूपम् रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बम् मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकिनीनां हुं हुं हुंकारबीजं हनति हनुमतं हन्यते शत्रुसैन्यम् दन्दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम् चाटितं वै सकलभुवतलं योगिनीवृन्दरूपम् क्षं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम् क्षें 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपम् रां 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 रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् वं वेदतत्त्वं बहुरचयजुषं सामचाथर्वरूपम् कं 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 कन्दनित्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां जरवमनशिरः पीडने नाशकस्त्वम् शंशंशसिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रम् वं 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 विश्वरूपं हहहसितं गर्जितं मेघक्षत्रम् तं त्रैलोक्यनाथं तपतिदिनकरं तं त्रिनेत्रस्वरूपम् कं कं कन्दर्पवश्यं कमलमनहरं शाकिनीकालरूपम् रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बम् मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकिनीनां हुं हुं हुंकारबीजं हनति हनुमतं हन्यते शत्रुसैन्यम् दन्दं दीर्घरूपं धरकरशिखरं पातितं मे
सकलभुवतलं योगिनी वृन्दरूपम् क्षं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्ष दुर्गम् क्षें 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 क्षेमतत्त्वं धनुरुहकुलम् उच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपम् रां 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 रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् वं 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 वेदतत्त्वं बहुरचयजुषं सामचाथर्वरूपम् कं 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 कन्दनित्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् त्रिभुवनपठितम् वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीना देशे विस्फोटकानां जरवमनशिरः पीडने नाशकस्त्वम्।